प्रशस्ते राम पादाभ्याम पादुके पर्युपास्महे आंध्रसंस्यं जयो रासीत् आसुदेश्वरवग्रहं भृशातुर सहोदर प्रणय खंडन स्वैरिना पदेन किमनेन मे वनमिहा वनादिच्छत इतीव परिहाय तन्निव वृते स्वयं यत्पुरा पदत्रमिदमद्रिये धृत जगत्त्रयं रङ्गिणः दशवदन विनाशं वाञ्छतो यस्य चक्रे दशरथमनघोक्तिं दण्डकारण्ययात्रा स च भरत विमर्दे सत्यसन्धस्त्वयासीत् रघुपतिपदरक्षे राजधानीं प्रयान्त्या अभ्युपेत विनिवृत्ति साहस देवि रङ्गपतिरत्र पादुके अत्यचेत भवति महीयसा भारतञ्च विभवेन मैथिलीम् अव्याहतां रघुपतेर्वहतः प्रतिज्ञाम् हंसाधिरोहणरसे विहते धरण्याः प्राधान्यवृत्त्य भवति मणिपादरक्षे स्पर्शं पदेन विगतव्यवधानखेदम् मन्त्राभिषेकविरहाद्भजता विशुद्धिं संस्कारवर्जनवशादभिसंस्कृतेन मूर्धानि नाय भरतो मणिपादुके त्वां रामाज्ञया विनिहितामिव राज्यलक्ष्मीम् रक्षार्थमस्य जगतो मणिपादरक्षे रामस्य पादकमलं समये त्यजन्त्यो किं दुष्करं तव विभूतिपरिग्रहो वा किं वा विदेहदुहितः कृपणा दशा सा सीता सहस्य सहसा चरणारविन्दात् भक्त्या नदे कृतपदा भरतोत्तमाङ्गे आरुह्य नागमभितो भवति विदेने मायूरचामरभरं मणिरश्मिजालैः मूर्धा मुकुन्दपदरक्षिणि बिभ्रतस्त्वाम् अविर्मदस्य रघुवीरमदावलस्य आमोदिभिः सपदि दानजलप्रवाहैः लभे चिरद्वसुमतीरुचिरं विलेपम् असप्रसाधयितुमम्ब तदा भवत्याम् दैवादकण्डसरदीव समुत्थितायां स्तोकावशेषसलिलाः सहसा बभूवुः साकेतयौवत विलोचनवारिवाहाः अन्ते वसन्नचरमस्य कवेः स योगी वन्यान् प्रगृह्य विविधान् उपदाविशेषान् आतस्थुषीं रघुकुलोचितमौपवाह्यं प्रत्युज्जगाम भवतीं भरतोपनीताम् मातस्त्वदागमनमङ्गलदर्शिनीनां साकेतपक्ष्मलदिशां चटुलाक्षिभृङ्गैः वतायनानि सहसा शतपत्वितानि जातानि तत्र वदनैर्मणिपादरक्षे साकेतसिंनि भवति मणिपादरक्षे माङ्गल्यराजनिकरैरवकीर्यमाण कीर्त्या स्वयंवरपतेर्भरतस्य काले वैवाहिकी जननि वह्निशिखे वरेजे क्षत्रेन्दुमण्डलवते मणिपादुके त्वं व्याधूतचामरकलापशरप्रसूना सत्योपभूविधसमग्रविकासहेतुः साकेतपौरवनिता नयनोत्पलानां प्रैक्षन्तवक्त्रैर्मणिपादरक्षे शत्रुञ्जयं शैलमिवाधिरूढाम् रामाभिधानप्रतिपन्नहर्षैः उत्तानितैरुत्तरकोशलास्त्वां द्रष्टुं तदा राघवपादरक्षे सीतामिव त्वां निवर्तमानाम् आसन् अयोध्यापुरसुन्दरीणाम् औत्सुक्यलोलानि विलोचनानि आस्थाय तत्र स्फुटबिन्दुनाथं स्तम्भे रमं तादृशसन्निवेशम् अदर्शयस्त्वं पुरमध्यभागे पदा विनित्वत्प्रणवाश्रयत्वं दशग्रीवस्तम्बे रमदलन दुर्दान्तहिरदे विहारस्वाच्छन्द्या द्विषदिरघुसिंहे वनभुवं स्ववात्सल्यक्रोडीकृतभरतशावेव भवति निराबाधां पादावनि न विजहौ कोसलगुहां कैकेयी वरदान दुर्दिन निरालोकस्य लोकस्य यते त्राणार्थं भरतेन भव्यमनसा साकेतमानीयत रामत्यागसहैरसह्यविरहं रङ्गक्षितीन्द्रस्य तते पादत्राणमनन्यतन्त्रफणितेरापीडमिडीमहि समुपस्थिते प्रदोषे सहसा विनिवृत्य चित्रकूटवनात्
అభజర్ పునర్జనపదం మత్సంధేనురివ పాదుకే భవతి